श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यासुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोत्रमिच्छामि कवचं यत् प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम्। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेताल रक्षोभिर्गृहश्चापि न बाध्यते। इदं कवचम् अज्ञात्वा यो जपेद्गणनायकम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तदेदं कवचं देवीर्दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चरसीरीरतः तिष्ठुपछन्दस्तु विघ्नेशो देवता परिकीर्तिताः। गम्बीजं शक्तियोरोङ्कारं सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लशदरुणसरोजादिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं। शक्त्या युक्तं गजास्यं पृथुतर जठरं नागयज्ञोपवीतं। देवं चन्द्रार्धचूर्णं सकलभयहरं विघ्नराजं नमामि। कवचम् गणेशो मे शिरा पातु हालं पातु गजाननः। नेत्रे गणपति पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीणो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिरुदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुह्यपूजतः। उरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेय्यां वक्रतुण्डो मे दक्षिणस्यामुमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः। पातु पातु गणक्रीणो सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो
पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तो वतु श्रीमान् सर्वथा शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियता शुचि एककालं द्विकालं वा त्रिकालं वापि भक्तिता न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्य सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशया मोहनस्तम्भनाकर्ष मारणोच्चाटनं स्वसं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहर देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयं करं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवद्धार येद्यो नरशुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्री एकाक्षर गणपति कवचं सम्पूर्णम्।